ओंकार बिंदु संयुक्तं नित्यं ध्यायन्ति योगिनां कामदं मोक्षदं तुभ्यं ओंकाराय नमो नमः। गुरु ब्रह्मा गुरुर्विष्णु गुरुदेव महेश्वर गुरु साक्षात् परं ब्रह्म तस्मै श्री गुरवे नमः। अज्ञानतिमिरान्धस्य ज्ञानाञ्जनशलाकया चक्षुरुन्मीलितं येन तस्मै श्रीगुरवे नमः। अखण्डमण्डलाकारं व्याप्तं येन चराचरं तत्पदं दर्शितं येन तस्मै श्रीगुरवे नमः। ध्यानमूलं गुरोर्मूर्ति पूजामूलं गुरोर्पदं मन्त्रमूलं गुरोर्वाक्यं मोक्षमूलं गुरोर्कृपा। मन्नाथ श्री जगन्नाथ मद्गुरु श्री जगद्गुरु मदात्मा सर्वभूतात्मा तस्मै श्री गुरवे नमः। जंदारु ब्रह्ममूर्ति प्रणवतनुधरं सर्ववेदान्तसारं भक्तानां कल्पवृक्ष भवजलतरणी सर्वतत्त्वानुतत्त्वं योगिनां हंसतत्त्वं हरिहरनमितं श्रीपति वैष्णवानां शैवानां भैरवश्च पशुपति परमशक्तितत्त्वं च शाक्तं बौद्धानां बुद्धसाक्षात् ऋषभजतिवर जैनसिद्धान्तसारं तं देव पातु नित्यं कलिकलुषहरं नीलशैलाजिनाथम्। अथ श्रीमद्भागवत महापुराण षष्ठ स्कंध द्वितीय अध्याय। विष्णुदूतमानंक द्वारा भागवत धर्म निरूपण ओ अजामिळर परमधाम गमन। नारायणं नमस्कृत्यं नरं चैव नरोत्तमं देवीं सरस्वतीं व्यासं ततो जयमुदीरयेत्। मूकं करोति वाचालं पङ्गुं लङ्घयते गिरिं यत्कृपातमहं वन्दे परमानन्दमाधवम्। निगमकल्पतरोर्गलितं फलं सुखमुखादमृतं द्रवसंयुतं पिबतं भागवतं रसमालयं मुहुरहो रसिका भुवि भावुकाः। श्रीशुक उवाच एवं ते भगवत्पुत्रा जमदूताभिभाषितम् उपधार्यार्थतान् राजन् प्रत्याहुर्नयको विदा। विष्णुदूता ऊचुः अहो कष्टं धर्मदृशां धर्मः स्पृशते सभां यत्रा दण्डेषु पापेषु दण्डो जैर्ध्रियते वृथा। प्रजानां पितरो ये च शास्तारः साधवः समा यदि स्यात्तेषु वैषम्यं किं जानति कं जानति शरणं प्रजा। प्रजानां पितरो ये च शास्तारः साधवः समा यदि स्यात्तेषु वैषम्यं कं जानति शरणं प्रजा। यदाचरति श्रेयान् अतितरस्ततदीहते स यत्प्रमाणं कुरुते लोकस्तदनुवर्तते। यस्यांके शिरवाधाय लोकः स्वपिति निर्वृतः स्वयं धर्मम् अधर्मं वा न हि वेद यथा पशु। सपथं न्यर्पितात्मानं कृतमैत्रम् अचेतनं विश्रम्भण्यो भूतानां सघृणो द्रग्द्रुमरति। अयं हि कृतनिर्वेशो जन्मकोट्यं हसामपि यद्व्याजहारविवशो नाम स्वस्त्ययनं हरे। एतनैव ह्यगोन्यस्य कृतं साधगनिष्कृतं यदा नारायणायेति जगाद चतुरक्षरम्। स्तेन सुरापो मित्रधृक् ब्रह्मः गुरुतल्पः स्त्रीराज पितृगोहन्ता ये च पातकिनो परे। सर्वेषामपि गवातां
इदमेव सुनिष्कृतं नाम व्याहरणं विष्णो जतस्तत् विषयामतिः न निष्कृतैरुदितैर्ब्रह्मवादिभिः तथा विशुद्धते भवान् व्रतादिभिः यथा हरेर्नामपदैरुदाहृतैस्ततुत्तमश्लोक गुणोपलम्बकम् नैकान्तिकं तद्धिकृतेऽपि निष्कृते मनः पुनर्धावति चेत् सत्पथे तत्कर्मनिर्हारम् अभीप्सतां हरेर्गुणानुवादः खलु सत्त्वभावनः अथैनम् आपनायत कृताशेषा घनेष्कृतं यत् असौ भगवन्नाम म्रियमाण समग्रयेत् साङ्केत्यं पारिहास्यं वा स्तोभं हेळनम् एव वा वैकुण्ठ नामग्रहणम् अशेषाघहरं वियुः पतितः स्खलितो भग्नः सन्दष्टः स्तप्तः आहत हरिरित्यवसेनाह उमान्नार्हति जातनाम् गुरुम्णां च लघुम्नां च गुरुणी च लघूनि च प्रायश्चित्तानि पापानां ज्ञात्योक्तानि महर्षिभिः तस्यान्यघानि पूयन्ते तपोदानजपादिभिः नाधर्मजं तद्हृदयं तदपि सङ्घ्रिं सेवया अज्ञानात् अथवा ज्ञानात् उत्तमो श्लोको नाम यत् संकीर्तत् अम्ममहों पुंसो दहेदेथो यथा नळ यथा गदं विर्जस्तमुपयुक्तं तदृच्छया अजानतोऽप्यात्मगुणं कुर्यान्मन्त्रोऽप्युदाहृतः श्रीशुक उवाच त एवं सुविर्निनीयं धर्मं भागवतं नृप तं जाम्यं पाषाणैर्मुच्यं विप्रं मृत्योरमुमुचन् इति प्रत्युदिता जाम्या दूता जात्वा जमान्तिके जमराज्ञे यथा सर्वं चाचक्षुररिरन्दम् द्विजः पाशात् विनिर्मुक्तो गतभिः प्रकृतिं गत बवन्दे शिरसा विष्णुः किङ्करान् दर्शनोत्सवः तं विवक्ष्युम् अभिप्रेत्य महापुरुषकिङ्करा सहसा पश्यतस्तस्य तत्रान्तर्दधरे नः अजामिळोपत्यकर्ण्यौ दूतानां जमकृष्णयो धर्मं भागवतं शुद्धं त्रैविध्यं च गुणाश्रयम् भक्तिमान् भगवत्यासु महाद्यं श्रवणात् हरे अनुतापो महानासीत् स्मरत्यो शुभमात्मनः अहो मे परमं कष्टम् अबुध विजितात्मनं जेनो विप्लावितं ब्रह्म वृषल्यां जायतात्मनाम् धिङ्मां विगर्हितं सद्भिर्दुष्कृतं कुलकज्जलं हित्वा बालां सतीं जोहं सुरापाम् असतीमगाम् वृद्धावनाथौ पीतरौ नान्यबन्धु तपस्विनौ ओहो मयाधुना त्यक्ता वकृतज्ञेन नीचवत् सोऽहं व्यक्तं पतिष्यामि नरके भृशदारुणे धर्मघ्नः कामिनो यत्र विन्दन्ति यमजातना किमिदं स्वप्नोऽस्मित् साक्षात् दृष्टं ह्यद्भुतं को जाता यद्यते जैमां व्यकर्षन् पाशपाणयः अथ ते क्व गतः सिद्धा चत्वारश्चारुदर्शना विमोचयन्यमानं बद्ध्वा पाशैरधो भुवः अथापि मे दुर्भगस्य विबुधोत्तमदर्शने भवितव्यं मङ्गलेन येनात्तं मे प्रसीदति अन्यथा म्रियमाणस्य नाशुचेर्वृषणीपते वैकुण्ठनामग्रहणं जिह्वावक्तुं महार्म्यति क्व चाहं कितवो पापो ब्रह्मज्ञो निरपत्रवः क्व च नारायणेत्येभं भगवन्नाममङ्गलम्
सोऽहं तथा गतिष्यामि गतचित्तेन्द्रियाणि यथा न भूयो आत्मानम् अन्धे तमसि मज्जये विमुच्य तमिमं बन्धम् अविद्याकामकर्मजं सर्वभूत सुहृत्सन्तो मैत्रः करुण आत्मवान् मोचये ग्रस्तयात्मानं जोषिन्मयात्ममायया विक्रीडतो जयैवाहं क्रीडामृग इवाधमः ममाहमिति देहादौ हित्वा मिथ्यार्थधीर्मतिं दास्यो मनो भगवती शुद्धं तत् कीर्तनादिभिः। श्रीशुक उवाच इति जातसु निर्वेदः क्षणसंगेन साधुषु गंगाद्वारम् उपैवाय मुक्ता सर्वानुबन्धना स तस्मिन् देवसदन आसीनो योगमाश्रित प्रत्याहृतेन्द्रियग्रामो जुजोज मनमात्मनि ततो गुणेभ्यात्मानं विजिज्वात्मसमाधिना जुजुजे भगवद्धाम्नि ब्रह्मण्यन् अनुभवात्मनि जर्ह्युपारतधिस्तस्मिन् द्राक्षित् पुरुषान् पुरः उपलभ्योपलब्धान् प्राक् बबन्धे शिरसा द्विजः हित्वा कळेवरं तीर्थे गंगायां दर्शनादनु सद्यः स्वरूपं जगृहे भगवत्पार्श्ववर्तिनां साकं विहाय सा विप्रो महापुरुष किङ्करैः हैमं विमानमारुह्य जजौ पत्र श्रियः पतिः एवं सविप्लावित सर्वधर्मा दास्यः पतिः पतितो करः कर्मणा निपात्यमानो निरये हतव्रतः सद्यो विमुक्तो भगवन्नाम गृह्णन् नातः परं कर्म निबन्धकृन्तनं मुमुक्षतां तीर्थपदानुकीर्तनात् न जत् पुनः कर्मसु सज्जतो मनो रजस्तमोभ्यां कलिलं ततोऽन्यथा ज एवं कर्मं गुह्यम् इतिहासं महापहम् शृणुयात् श्रद्धया युक्तो यश्च भक्त्यानुकीर्तयेत् न वै स नरकं जाति दीक्षितो जमकिङ्करैः यद्यपि अमङ्गलो मर्त्यो विष्णुलोके महीयते म्रियमाणो हरेर्नाम गृणन् पुत्रोपचारितम् अजामिळोऽप्यगाद्धाम किं पुनः श्रद्धया गृणान् इति श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां षष्ठस्कन्धे अजामिळोपाख्याने द्वितीयोऽध्यायः भीमस्यापि रणे भङ्गो गुणे अपि मतिभ्रमं यदि शुद्धं अशुद्धं वा मम दोष न विद्यते श्रीकृष्णार्पणमस्तु श्रीकृष्णार्पणमस्तु श्रीकृष्णार्पणमस्तु।